ततः गुरोः द्वितीयं लक्षणम् उक्तं वर्तते शुद्धभावः इति। शुद्धभावो नाम शुद्ध स्वभावः, शुद्ध अभिप्रायः, शुद्धः भावः अभिप्रायः यस्य सः शुद्धभावः। यः सर्वदापि मनसा परस्य हितमेव चिन्तयति, वाचा परस्य हितमेव उपदिशति, शरीरेण च हितमेव आचरति, सः शुद्धभावः इत्युच्यते। यश्च मनसा इतरस्य द्रोहं चिन्तयति, वाचा शरीरेण च परस्य हितं कुर्वाण इव आचरति, सः न शुद्धभावः किन्तु सः वञ्चकः इत्युच्यते।